उरुकाये वैदगं सर्वं जगभूतं च भाव्यम् उदामृततशैसानो जदन्नेनातिरोहति स्वाहावान् च महिमातो जायाच्च पूरुकः पादौ च विश्वाभूतानि त्रिपादस्यामृतं दिवि स्वाहादूर्दौदयपूर्वः पादौ से भवत् पुनः ततो ततो विराड जायत विराजो हरिपूर्वः सजातो अचरिचलपच भूमिमतो पुरः स्वाहा तस्मात् सर्वभूतः समृतं मृगराजं पशुस्ताच्चे वायव्यानारण्याग्राम्या च जी स्वाहा तस्मात् सर्वभूतरिचः सामान्य जगिरे छन्दागुंस जगिरे तस्मात् अजायत स्वाहा तस्मात् अजायन्त जे केचो भयादतः गावो हजगिरे तस्माजाता अजावयः स्वाहा तज्ञं वरेकिपक्षन्वरखं जातमग्रतः तेन देवाय जन्त जपरकं व्यगतो कथिताभ्यकल्पयन्ना मुखं किमस्यासे किं बाहु किमोरोपादौ चेते स्वाहा ब्राह्मणो समुखमासीत् बाहुराजन्यः घटः ऊरो तदसजपैश्चापजागुशूद्रो अजायत स्वाहा मनशो जातचक्षुर्जो अजायत श्रोत्राद्वायु प्राणशुमुखादग्निरजायत स्वाहाभ्यासीदन्तरिक्षमं सैन्यो समवर्तता प्रजां भूमिर्दिशः श्रोत्रादः लोकाः अकल्पयन् स्वाहा हविका देवाधिजमतन्वता वसन्तो शासीदाजङ्ग्रिग्महित्वा सर्ववे स्वाहास्यासन् परिदयत्रे सततमिदः कृताः देवाजगन्तन्वानावदन् स्वाहा जगमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नादि अनाकं महिमानो सजन्तजत पूर्वे साजासन्ति देवाः स्वाहा इदं विष्णवे च पवित्रे तानि तवे पदं माधवोढवचवागुन्दरे स्वाहा ओम हिरण्यवर्णावर्णीं सुवर्णरश्मिं चन्द्राग्रणमयं लक्ष्मीं जातवेदो माः स्वाहा लक्ष्मी मनमगामिनीं यस्यां वर्णमिन्देयं कामस्वं स्वाहा प्रबोधिनीं श्रियं देवीमुपहे श्रीमां देवी विष्टां स्वाहा तुरन्तीं कृपां दुर्वयन्तीं पद्मे सामधुरनाथामि वैर्यं स्वाहा चन्द्रां प्रभासां यस्या ज्वलन्तीं त्रैलोक्ये देवी चट्टावतारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मी वेणष्टां कामिनीं स्वाहा आदित्यवर्णे वनस्पतिस्थां विश्वोत्पन्नादसदानन्दो लक्ष्मी स्वाहा स्वाहा